जय श्री हरि। ओम नमः शिवाय। रुद्री पाठको धेरै ठुलो महत्व बताइएको छ। भगवान श्री शिवजीको कृपा प्राप्ति भयो। साम्बसदा शिवजीको कृपा जसलाई प्राप्ति हुन्छ उनीहरूका सारा सङ्कटहरू नाश हुन्छ। त्यसैले भगवान शिवजीको कृपा आशीर्वाद प्राप्तिका लागि नित्य रुद्री पाठ श्रवण गर्नुपर्दछ भनेर भनिएको छ। यसका फाइदा धेरै छन्। हजुरहरूका सन्तानले उन्नति प्रगति गर्न सकिरहेका छैनन्। विभिन्न पठन पाठनमादेखि लिएर कार्यक्षेत्रमा विद्यामा हानि भइरहेको छ। विभिन्न आफ्ना जीवनमा दुस्वप्नहरू आइरहेका छन्। खराब सपना देखिन्छ अनि घरमा पनि विभिन्न कलह क्लेश भइरहन्छ। यस्ता विविध समस्याहरू निवारणका लागि नित्य घरमा रुद्री पाठ लगाउनु पर्दछ। अब नित्य हामीले गुरुलाई बोलाएर पाठ गराउन त सक्दैनौँ, तर अहिले कति सजिलो छ। टिभीको माध्यमबाट, मोबाइलको माध्यमबाट घरमा नित्य रुद्री पाठ हजुरहरूले श्रवण गर्न सक्नुहुन्छ। घरमा वरिपरि रहेका नकारात्मक ऊर्जाहरू पनि हटेर जान्छ। शरीरमा शक्ति बढ्दछ अनि भगवानको कृपाले घर परिवारमा सुख शान्ति समृद्धि प्राप्ति हुन्छ र पछि पुण्य धेरै प्राप्त गरेर मोक्ष पनि प्राप्ति हुन्छ। मृत्यु पछाडिको पनि फाइदा छ भने अहिले हामी जीवित हुँदाखेरि पनि रुद्री पाठको धेरै ठुलो फाइदा बताइएको छ। त्यसैले हामीले यो एकदम महत्त्वपूर्ण भएका कारणले गर्दा पहिली पोहोर परारको वर्षमा पनि रुद्री पाठ राखेका थियौँ। यो हजुरहरूकै कल्याणका लागि हो। आफूले राम्रो विश्वास गरेर श्रवण गरियो दैनिक भने पूर्ण फल प्राप्ति हुन्छ। त्यसैले आफूले श्रवण गर्नुहोला, घर परिवारका सदस्यलाई श्रवण गराउनुहोला। विद्यार्थीले त झन् यो जुन श्रावण महिना छ र अरू बेला पनि नित्य रुद्री पाठ श्रवण गर्नुपर्दछ। भगवान शिवजीको भक्त बन्नुपर्दछ भन्ने यस्ता कुराहरू रहेका छन्। नित्य हजुरहरूले रुद्री पाठलाई श्रवण गर्नुहोला। आउनुहोस्, रुद्री पाठ हामीले सुरुदेखि अन्तिमसम्म सम्पूर्ण यसै भिडियोमा राखेका छौँ। पुरा श्रवण गर्नुहोला। आउनुहोस्, अब हामी सर्वप्रथम षडङ्ग न्यास श्रवण गरौँ र षडङ्ग न्यास गरिसकेपछि त्यस पछाडि रुद्री पाठलाई हामीले श्रवण गर्नेछौँ। अथ षडङ्ग न्यासः। हरिः ॐ मनोज्योतिर्जुषतामा यस्य बृहस्पतिर्जन्यमिमन्तनो त्वरिष्ठं जन्यगुं समिमं दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठा। ॐ हृदयाय नमः। हरिः ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासां जौहा इव प्रभयामुज्जिहानाः प्रभानभः शिश्रते नाकमथ। ॐ शिरसे स्वाहा। हरिः ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं साम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखायै वसत। हरिः ॐ मर्माणिते बर्मणा छादयामि सोमसद्वाराजामृतेन नुवसताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेव मदन्तु। ॐ कवचाय हुम्। हरिः ॐ विश्वत चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वत सपात सम्बाहुभ्यान्तमति सम्पतद्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौषट। हरिः ॐ मानसतो केतनयेमान आयुषिमानो गोखुमानो अश्वेखुरीरिखा मानो वीरान् रुद्रभामिनो बधीरे अविक्मन्तः सदमित्वा हवामहे। ॐ अस्त्राय फट्। अथ ध्यानम्।
ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमवरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ रुद्रे प्रथमोऽध्यायः। श्रीगणेशाय नमः। हरिः ॐ गणानान्तु वा गणपतिगुं हवामहे प्रियाणान्तु वा प्रियपतिगुं हवामहे निधीनान्तु वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहतुष्णिहा ककुपशुचिभिः साम्यान्ततुवा द्विपदाज्याश्चतुःपदास्त्रिपदाज्याश्च खट्पदाः विच्छन्दाज्याश्च सच्छन्दाः शुचिभिः साम्यान्ततुवा सहसतोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वाले वीरे रथ्यो नरस्मिन् जजाग्रतो दूरमुदैति दैवन्ततु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो जन्ये क्रेवन्ति विदधे क्षुधीराः यदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्न रेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतां भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन जुन्यसतायते सपता होता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् रेचः सामजजुगुखी जस्मिन् प्रतिष्ठिता रथना भाविवाराः जस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिव जन्मनुख्यान्ने नीयते भीषुभिर्बाजिन इव हृत्प्रतिष्ठां जदजिराञ्जविष्ठां तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरेखा। अथ रुद्रे द्वितीयोऽध्यायः। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतः प्रत्वात् तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्ये नातिरोहति एतावानस्य महिमातो ज्यायां स पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत् पुरुषः पादोऽस्याभवत् पुनः ततो बिह्वं व्यकरामतशासनानशने अभि ततो विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्य तपसाद् भूमिमथो पुरः तस्माद्यज्ञात सर्वभूतः सम्भृतां प्रेषदाज्याम् पशुंस्तां सगरे वायव्या नारण्या ग्राम्या सज्ये तस्माद्यज्ञात सर्वभूत रेचः सामानि जज्नीरे छन्दागुंसि जज्नीरे
तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावो हजनिरे तस्माजाता अजावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखयशजे यत्पुरुषां व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदव्यागुशूद्रो अजायत चन्द्रमा मनसो जातसक्षोः सूर्यो अजायत श्रोत्राद्वायुः प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशीर्ष्णोर्द्योः समवर्तत पदव्यां भूमिर्दिशः श्रोत्रा तथा लोकाम् अकल्पयन् यत्पुरुषेण हविखा देवा यन्यमतान्वत बसन्तोऽस्यासीदाज्यं ग्रीष्म इदमः शरद्धभिः सप्तास्यासन् परिधय स्त्रीः सप्तसमिधः कृताः देवाज्यज्ञन्तन्वाना अवदनान् पुरुषां पशोम जिज्ञेन जिज्ञमयजन्त देवासतानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त चित्रपूर्वे साद्याः सन्ति देवाः अद्भ्यः सम्भृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा भेदद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे भेदाहमेतं पुरुषं महान्तमादित्यवरन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो ज्यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचां ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् दृष्ट्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीस्तते लक्ष्मीस्तपत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनोऽभ्यातम् ईशान्निघाणामुम् ईखाण सर्वलोकम् ईखाण हरिः ॐ आसुः। अथ रुद्रे तृतीयोऽध्यायः। हरिः ॐ आसुः शिशानो बृहभो न भीमो घनाघनः क्षोभणसरेखैनां साङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत साकमिन्द्रः साङ्क्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जिह्वो नर इखुहस्तेन वृषणा स इखुहस्तैः सनिखाङ्गिभिर्वशी सगुंस्रष्टा सयुध इन्द्रो गणेन सगुंस्रष्टजितसोमपा बाहुसर्द्युग्रधन वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा
मित्राम् अपवाधमान प्रभञ्जन्ति सेनाः प्रमृळो ज्युधा जयन्नस्माकमेध्यवितारथानाम् बलविन्याय तथा वीरः प्रवीरः सहस्वान् बाजी सहमान उग्रः अविवीरो अभिसत्वासहो जातैत्रमिन्द्ररथमातिष्ठ गोवेत्त गोत्रभिदङ्गो भिदं वज्रबाहुञ्जयन्तमस्मप्रमृळन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रेतनाखाढयुध्योऽस्माकगुं सेना अवतु प्रयुतसु इन्द्र आसानेता बृहस्पतिर्दक्षिणाजन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्राम इन्द्रस्य वृषो वरुणस्य राण्य आदित्यानां मरुतागुंसर्द उग्राम महामनसां भुवनस्य वानाङ्गोको देवानां जयतामुदस्तथात् उद्धरेखाय मघवन्नायुधान्युसत्वनां मामकानां मनागुंसि उद्वृत्रहन्वाजिनां बाजिनान्युद्रथानां जयतां जन्तु घोषाः अस्माकमिन्द्रः समृते खुद्वजे ख्वस्माकं ज इह वसता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्माम् उदेवा अवता हवेखु अमीखां चितं प्रतिलोभयन्ति गृहाणाङ्गान्यपुवे परेहि अभिप्रेहि निर्दहरित सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सरभ्ये ब्रह्म सघुंसिते गच्छामित्रान् प्रपद्य स्वमामीखां कञ्चनोत्सिका प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रा वः सन्तु बाहवो नाद्रख्या यथा सथ असौज्यासेना मरुतः परेखामभ्येति न ओजसा स्पर्धमान ताङ्गुहत तमसा पभ्रते न ज्यथामि अन्यो अन्यन्न जानन् जत्रबाणाः सम्पतन्ति कुमाराभ्यशिखा इव तान् इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाः शर्म जच्छतु मर्माणिते बर्मणा छादयामि सोमसद्वाराजा मृतेनानुवसताम् उरोर्बरीयो वरुणस्ते क्रीडोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ बिभ्राट् अथ रुद्रे चतुर्थोऽध्यायः हरिः ॐ बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्ददद्यन्यपता बभिरुतं भातजूतो जो अभिरक्षति मना प्रजाः कुपोख पुरुधा विराजति उदित्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तं जनाम् अनु त्वं वरुण पश्यसि दैव्या वध्वर्यो आगतगुं रथेन सूर्यत्वचा मध्वाजन्यगुं समञ्जाते तं प्रत्नथायम्भेन चित्रं देवानां तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं भरेहि खदगुं स्वर्भिदाम्
प्रतीचीनं त्रिजनन्दो हसे धुनिमाशुञ्जयन्तमनुयासु वर्धसे अयं वेनस्तोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसोऽभिमानि इममपागुसङ्गमे सूर्यस्य शिशुन्न विभ्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तु हस्य आन इडाविर्विदधे सुषस्ति विश्वानरः सविता देव एतु अपि यथा युवानो मत्सधानो विश्वं जगदभिपितुवे मनीखा यद्यकचभृत्रः नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तरणिर्विश्वदरे सतो ज्योतिःक्रेदसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्या कर्तोर्वेततगुं संजभार जदेदयुक्तः हरितः सदसधादान्द्रात्रिभासस्तनुतेषिमस्मै तान्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपसदधे अनन्तमान्यदृषदस्य पाजः कृष्णमान्यधरितः सम्भरन्ति बडमहामसि सूर्यबडादित्यमहामसि महस्ते सतो महिमापनस्यते दादेव महामसि वसूर्यस्रवसा महामसि सद्रादेव महामसि मह्नादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्य विश्वेदिन्द्रस्य भक्ष्यत भसो निजाते जनमान ओजसा प्रतिभागन्नदीधिम अधिया देवा उदिता सूर्यस्य निरगुंहसः पिप्रेता निरवद्यात् तान्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्योः आकृष्टेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्याञ्च हिरण्येन सविता रथेन देवो याति भुवनानि पश्यन् हरिः ॐ नमस्ते। अथ रुद्रे पंचमोऽध्यायः। हरिः ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नसतन्वासन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते विवर्षस्तवे शिवाङ्गिरिद्रतां कुरु माहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असत् अद्य वोचदधियुक्ता प्रथमोदयभ्योऽभिषक् अहिंस सर्वाञ्जं भयन्त सर्वाश्च जातु धान्यो धराचिः पराशुभ अशौचस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गुंरुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुहेडर इमहे असौजो वसर्पति नीलग्रीवो बिलोहिता उदैनाङ्गोपा अदृशान्नदृशान्नुदाहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अधोजे अस्य सत्वानो हान्तेभ्यो करान् नमः
प्रमुञ्च धन्वनस्त्वमुभयोरात्म्योर्यां ज्यासते हस्त इखवः पराता भगवो बप भिजन्धनुः कपर्दिनो विसर्यो बाणवाम् उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तया समान विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज एगोधिस्तवारे अस्मान् निधेहिताम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते कुदे निसीर्ज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो मोहान्तमुतमानो अर्भकमान उक्षन्तमुतमान उक्षितां मानो बधिः पितरं मोतमातरं मान प्रियास्तानवो रुद्ररीरिखः मानसतो केतनये मान आयुखि मानो गोकुमानो अस्वे खुरीरिखः मानो वीरान् रुद्रभाविनो बधिरे अविक्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशांस पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सख्विञ्जराय त्विहीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बवलुषाय नमो बवलुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा इने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे बाढिजाय कक्ष्याणां पतये नमो नम उचैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृत्स्नाय तया नमः कृत्स्नाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय सतेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रेकायिभ्यो जिघाघुषद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नगतं चरद्भ्यो विक्रेन्तानां पतये नमः नम उष्णीखिळे गिरिचराय कुरुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यः नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यः नमो नम आयच्छद्भ्यो षड्भ्यः नमो नमो विसृज्यद्भ्यः नमो विसृज्यद्भ्यो विद्यद्भ्यः नमो नमः स्वपद्भ्यो जाग्रद्भ्यः नमो नमः शयानेभ्यः आसीनेभ्यः नमो नमस्तिष्ठद्भ्यो धावद्भ्यः नमो नमः सभाभ्यः सभापति
स्वपतिभ्यस्सवो नमो नमो स्वेभ्यो स्वपतिभ्यस्सवो नमो नम आव्याधिनीभ्यो बिभिर्यन्तिभ्यस्सवो नमो नम उगणाभ्यस्त्रिगुं अतिभ्यस्सवो नमो नमो गणेभ्यः नमो गणेभ्यो गणपतिभ्यस्सवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्सवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यस्सवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्सवो नमो नमः सेनाभ्यः सेनानिभ्यस्सवो नमो नमो रथिभ्यो अरथेभ्यस्सवो नमो नमः क्षत्रेभ्यः संग्रहीत्रेभ्यस्सवो नमो नमो महद्भ्यो अर्वकेभ्यस्सवो नमः नमस्तक्षभ्यो रथकारेभ्यस्सवो नमो नमः कुलालेभ्यः कर्मारेभ्यस्सवो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यस्सवो नमो नमः स्वनिभ्यो मृगयुभ्यस्सवो नमो नमः स्वभ्यः नमः स्वभ्यः स्वपतिभ्यस्सवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिबिभिष्टाय च नमो मीढुष्टमाय चेखुमते च नमो रस्वाय नमो रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्धाय च सवृधे च नमो घ्र्याय च प्रथमाय च नम आसवे नम आसवे चाजिराय च नमः शीघ्र्याय च शिव्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुध्न्याय च नमः शोभ्याय नमः शोभ्याय च प्रतिसर्ज्याय च नमो ज्याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्ज्याय च खल्याय च नमो बन्याय नमो बन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो विल्मिने नमो बिल्मिने च कवचिने च नमो भरमिने च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो धृष्णवे नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुदिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च भट्याय च नमो विद्याय च तप्याय च नमो नेग्ध्याय च विद्युत्याय च नमो बर्ह्याय च बर्ह्याय च नमो भात्याय नमो भात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमोग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय
नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्ज्याय च वार्ज्याय च नमः प्रतरणाय चोतरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सक्प्याय च फेम्याय च नमः सिकत्याय नमः सिकत्याय च प्रवाह्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलसताय च नमः हिरण्याय च प्रभत्याय च नमो भ्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो रेदज्याय च निवेद्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुखियाय नमः सुखियाय च हरिद्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सुर्व्याय च नमः पर्णाय नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः एकुकृद्भ्यो धनुष्कृद्भ्यः सवो नमो नमो वः किरीकेभ्यो देवानागुरेदयेभ्यो नमो भिचिन्वत्केभ्यो नमो भिक्षिणकेभ्यो नमः आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनामाभिर्मारोग्मोचनः किञ्चनाममत्त इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुराम् ज्याते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवारुतस्य भेखजी तयानो मृडजीवसे परिनो रुद्रस्य हेतृप्रणक्तु परित्वैकस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुक्वमीढ्वस्तोकायतनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं भसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः ज्यास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः परासीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां तेखागुंसहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवादि तेखागुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेखागुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेखागुंसहस्रयो जने वधन्वानि तन्मसि जे वृक्षे कुशस्मिञ्जरा नीलग्रीवाभिलोहिताः तेखागुंसहस्रयो जने वधन्वानि तन्मसि ये भूतानामधिपतयोभिशिखासः कपर्दिनः तेखागुंसहस्रयो जने वधन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्युधः तेखागुंसहस्रयो जने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः तेखागुंसहस्रयो जने वधन्वानि तन्मसि जैन्ये कुविविध्यन्ति पात्रे कुपिबतो जनान् तेखागुंसहस्रयो जने वधन्वानि तन्मसि
ज एतावन्तः स भूयागुंसः दिशो रुद्राभितस्थिरे तेखागुंसहस्रयो जने वधन्वानितान्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्भरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदिचिर्दशोर्ध्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विष्मो जसनोद्वैष्टितमे खान्दं भेदद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदिचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विष्मो जसनोद्वैष्टितमे खाञ्जं भेदद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदिचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विष्मो जसनोद्वैष्टितमे खाञ्जं भेदद्मः हरिः ॐ एखते अथ रुद्रे षष्ठोऽध्यायः हरिः ॐ एखते रुद्रभागः सहस्वस्राम्बिकया ताञ्जुखस्वाहैखते रुद्रभाग आकुशते पशुः अवरुद्रमदीमह्यवदेवान्त्र्यम्बकाम्ब यथानोभस्य संस्करद्यथानः श्रेयसंस्करद्यथानोऽभ्यवसाययात् नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीः न तं विदाथज इमा जजानान्यदुःखमाकमन्तरं बभूव निहारेण प्रावृता जलप्याचासूत्रेव उक्थसा ससरन्ति विश्वकर्मा यजनिष्ठदेव आदिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितो खधीनामपाङ्गर्भं व्यदधात् पुरुत्र मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विगिरिद्रविलोहित नमस्ते अस्तु भगवः ज्यास्ते सहस्रगुंहेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां तेखागुंसहस्रयो जने वधन्वानितान्मसि भयगुंसोमव्रते तव मनस्तनूः बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्वस्राम्बिकया ताञ्जुखस्वाहैखते रुद्रभाग आकुशते पशुः अवरुद्रमदीमह्यवदेवान्त्र्यम्बकं यथानोभस्य संस्करद्यथानः श्रेयसंस्करद्यथानोऽभ्यवसाययात् भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेखे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामुतः एतते रुद्रा वसन्ते न परो मुजवतोतिः अवततधन्वा पिनाकावसः कृतिवासा अहिगुंसन्नः शिवोतिः
त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं जदेवे त्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसि निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च अथ रुद्रे सप्तमोऽध्यायः हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासवांसाभियुगवाच विक्षिपः स्वाहा अग्निगुंहृदयेन शनिगुंहृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवं जघ्न सर्वं तस्नाभ्यामीशानं मन्युना महादेवमन्तः परिसभ्येनोग्रं देवं वनिष्ठुना वसिष्ठनुः सिंहिनिकोश्याभ्याम् उग्रलोहितेन मित्रगुंसो व्रत्येन रुद्रं दौर्व्रत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रशान्तः पार्श्व्यां महादेवस्य चक्रे सर्वस्य वनिष्ठुः पशुपतेः पुरी तत् भाजस्य मे प्रसवस्य मे प्रयतिस्य मे प्रसितिस्य मे धीतिस्य मे क्रतुस्य मे स्वरस्य मे श्लोकस्य मे श्रवस्य मे श्रुतिस्य मे ज्योतिस्य मे स्वस्य मे जनेन कल्पन्तां प्राणस्य मे पानस्य मे ध्यानस्य मे शुष्य मे चितं च म आधीतं च मे वाक् च मे मनस्य मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जनेन कल्पन्ताम् इमा मे अग्न इष्टकाधेनवः सन्तु वेका च दश च दश च शतं च सहस्रं च सहस्रं चायुतं च युतं च नियुतं च नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च समुद्रस्य मध्यं चान्तस्य परार्धसहिता मे अग्न इष्टगाधेनवः सन्तु वामुत्रामुखलोके विश्वत चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वत सपात संबाहुव्यन्तमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकः हरिः ॐ रेचं वाचम् अथ रुद्रे अष्टमोऽध्यायः हरिः ॐ रेचं वाचं प्रपदे मनोजजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो भाति त्रीणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम् अगुंहिष्टो मत्सदन्धसः दृढाचिदारुजेभ्यसु अभिखुणः सखीनामभिता चरित्रेणां शतं भवास्युतिभिः कया त्वन्न उद्याभिप्रमन्दसे बृहन्न कया स्तोत्रेभ्य आभर इन्द्रो विश्वस्य राजति सान्नो अस्तु द्विपदे साञ्चतुःपदे सान्नो मित्रः संवरुणः सान्नो भवत्वर्ज्यमा सान्न इन्द्रो बृहस्पतिः सान्नो विष्णुरुक्रमः सान्नो बातः भवतागुं सान्नस्तपतु सूर्यः
सन्नः कनिक्रदद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिधेयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणारातव्या सन्न इन्द्रापूषणा वाजसातो समीन्द्रा सोम सुविताय संयोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः श्योना पृथिविनो भवान् रक्षराणि वेशनि यथा नः सर्मसप्रथाः आपो हिष्टामयो भुवसतान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतिरिव मातरः तस्मा अरङ्गमामवोजशिक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रेगुंहमामित्रस्य मा चक्षुगा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे द्रेते द्रेगुंहमाज्योक्ते सन्द्रेषि जीव्या संज्योक्ते सन्द्रेषि जीव्या सम नमस्ते हरसे सोचिखे नमस्ते अस्पर्शिखे अन्यासते अस्मत्पन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते सतना इत्नावे नमस्ते भगवन्नस्तु जियतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वैष्टिजं च वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् तपसेम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयस शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो अथ स्वस्ति प्रार्थना मंत्रः हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न शतार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधिखुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः शान्तु मह्यं विष्णोरराटवसि विष्णोः स्नप्रेष्ठो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता भातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो
नमो मनोन्मनाय नमः अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायसपोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि पराशुभ जर्भद्रन्तन्न आशुभ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेखां वा एक वेदानागुं रसोजसाम सर्वेखामेवै न मे तद्वेदानागुं रसेनाभिहिंसति। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः। सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। अनेन श्रीरुद्राभिषेककर्मणा श्रीभगवानी शङ्करमहारुद्रः प्रियन्तां नमः। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ॐ श्री साम्ब सदाशिवार्पणमस्तु।